अथ एकाशीतितमः सर्गः। ततो नान्दीमुखीम् रात्रिम् भरतम् सूतमागधाः तुष्टुभुः सविशेषज्ञाः स्तवैर्मङ्गलसंस्तवैः सुवर्णकोणाभिहतः प्राणदद्या मदुन्दुभिः दध्मुः शङ्खाश्च शतशो वाद्यांश्चोच्चावचस्वरान् सतूर्यघोषः सुमहान् दिवमापूरयन्निव भरतम् शोकसन्तप्तम् भूयः शोकैररन्धयत् ततः प्रबुद्धो भरतस्तम् घोषम् सन्निवर्त्य च नाहम् राजेति चोक्त्वा तम् शत्रुघ्नमिदमब्रवीत् पश्य शत्रुघ्नकैकेय्या लोकस्यापकृतम् महत् विसृज्य मयि दुःखानि राजा दशरथो गतः तस्यैषा धर्मराजस्य धर्ममूला महात्मनः परिभ्रमति राजश्रीर्नौरिवाकर्णिकाजले यो हि नः सुमहान्नाथः सोऽपि प्रव्राजितो वने अनया धर्ममुत्सृज्य मात्रा मे राघवः स्वयम् इत्येवम् भरतम् वीक्ष्य बिलपन्तमचेतनम् कृपणारुरुदुः सर्वाः सुस्वरम् योषितस्तदा तथा तस्मिन् बिलपदि वसिष्ठो राजधर्मवित् सभामिक्ष्वाकुनाथस्य प्रविवेशमहायशाः शातकुम्भमयीम् रम्याम् मणिहेमसमाकुलाम् सुधर्मामिव धर्मात्मा सगणः प्रत्यपद्यत स काञ्चनमयम् पीठम् स्वस्त्यास्तरणसंवृतम् अध्यास्त सर्ववेदज्ञो दूताननुशशाश च ब्राह्मणान् क्षत्रियान् योधा नमात्यान् गणवल्लभान् क्षिप्रमानयता व्यग्राः कृत्यमात्ययिकम् हिनः स राजपुत्रम् शत्रुघ्नम् भरतम् च यशस्विनम् युधायितम् सुमन्त्रम् च ये च तत्र हिता जनाः ततो हलहला शब्दो महान् समूदपद्यत रथैरश्वैर्गजैश्चापि जनानामुपगच्छत ततो भरतमायान्तम् शतक्रतुमिवामराः प्रत्यनन्दन् प्रकृतयो यथा दशरथम् तथा हृदयवतिमिनागसंवृतः स्तिमितजलो मणिशङ्खशर्करः दशरथसुतशोभिता सभा स दशरथे बभूवसा पुरा। इत्यार्षे श्रीमद् रामायणे वाल्मीकीये आदिकाव्ये अयोध्याकाण्डे एकाशीतितमः सर्गः।